तृतीयस्कन्धः अथ पञ्चमोऽध्यायः फ्रम् श्लोका 26. कालवृत्त्या तु मायायां गुणमय्याम् अधोक्षजः कालवृत्त्या तु मायायां गुणमय्यात्मदोक्षजः कालवृत्त्या तु मायायां गुणमय्यामदोक्षजः पुरुषेण आत्मभूतेन वीर्यमाधत्त वीर्यवान् पुरुषेण आत्मभूतेन वीर्यमादत्त वीर्यवान् पुरुषेण आत्मभूतेन वीर्यमादत्त वीर्यवान् कालवृत्त्या तु मायायां गुणमय्यामधोक्षजः पुरुषेण आत्मभूतेन वीर्यमादत्त वीर्यवान् ततो भवन्महत्तत्त्वम् अव्यक्तात् कालचोदितात् विज्ञान आत्मात्मदेहस्थम् विश्वं व्यञ्जन्तमोऽनुदः सोऽपि अंशगुणकालात्मा भगवद्दृष्टिगोचरः सोऽपि अंशगुणकालात्मा भगवद्दृष्टिगोचरः सोऽपि अंशगुणकालात्मा भगवद्दृष्टिगोचरः आत्मानं व्यकरोदात्मा विश्वस्यास्य शिक्षया आत्मानं व्यकरोदात्मा विश्वस्यास्य विसृक्षया आत्मानं व्यकरोदात्मा विश्वस्यास्य विसृक्षया सोऽपि अंशगुणकालात्मा भगवद्दृष्टिगोचरः आत्मानं व्यकरोदात्मा विश्वस्यास्य विसृक्षया महत्तत्त्वाद्विकुर्वाणात् अहं तत्त्वं व्यजायत कार्यकारणकर्त्रात्मा भूतेन्द्रियमनोमयः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा वैकारिकस्तैजसश्च तामसश्चेत्स्यहं त्रिधा अहं तत्त्वाद्विकुर्वाणात् मनो वैकारिकातभूत् अगं तत्त्वात् विकुर्यानाद् मनोवैकारिकादभूत् अगं तत्त्वात् विकुर्यानाद् मनोवैकारिकादभूत् वैकारिकाश्च ये देवा अर्थाभिव्यञ्जनं यतः वैकारिकाश्च ये देवः अर्थाभिव्यञ्जनं यतः वैकारिकाश्च ये देवः वैकारिकाश्च ये देवा अर्थाभिव्यजनं यतः वैकारिकस्तैजसश्च तामसश्चेत्यहं त्रिधा
अगम तत्त्वात् विकुर्वाणन् विकुर्वाणात् मनोवैकारिक अहं तत्त्वाद् अगम तत्त्वात् विकुर्वाणात् विकुर्वाणाद् मनोवैकारिकादभूत् वैकारिकाश्च ये देवा अर्थाभिव्यजनं यतः अर्थाभिव्यञ्जनं यतः अर्थाभिव्यञ्जनं यतः अर्थाभिव्यञ्जनं यतः तैजसानीन्द्रियाण्येव ज्ञानकर्ममयानि च तामसो भूतसूक्ष्मादिः यतखं लिङ्गमात्मनः कालमायांशयोगेन भगवद्वीक्षितं नभः कालमासांशयोगेन कालमायांशयोगेन भगवद्वीक्षितं नभः कालमायांशयोगेन भगवद्वीक्षितं नभः नभसो सुनृतं स्पर्शं विकुर्वन्नर्ममे निलम् नभसोऽनुसृतं स्पर्शं नभसः अनुसृतं स्पर्शं नभसोऽनुसृतं स्पर्शं विकुर्वन्निर्ममे निलौ नभसोऽनुसृतं स्पर्शं विकुर्वन्निर्ममे निलौ कालमायांशयोगेन भगवद्वीक्षितं नभः नभसो अनुसृतं स्पर्शं विकुर्वन्निर्ममे निलौ अनिलोऽपि विकुर्वाणः नभसोरुबलान्वितः ससर्जरूपतन्मात्रं ज्योतिर्लोकस्य लोचनम् अनिलेनान्वितं ज्योतिः विकुर्वत् परवीक्षितम् अनिलेनान्वितं ज्योतिः विकुर्वत् परवीक्षितम् अनिलेनान्वितं ज्योतिः विकुर्वत् परवीक्षितम् आधं ताम्बोरसमयं कालमायांशयो गतः आदत्ताम्बोरसमयं कालमायांशयो गतः आदत्ताम्बोरसमयं कालमायांशयो गतः अनिलेनान्वितं ज्योतिः विकुर्वत् परवीक्षितम् आदत्ताम्बोरसमयं कालमायांशयो गतः हरे कृष्णा हरे कृष्णा கேக்குறதா இப்ப எனக்கு கேக்குறது திருப்பி சொல்லுங்க திருப்பி கட் பண்ணிட்டு கொண்டு வரணுமா முப்பத்தி நாலாவது ஸ்லோகம் ஆமா अनिलेनान्वितं ज्योतिः विकुर्वत् परवीक्षितौ आदत्ताम्बोरसमयौ
कालमायांशयोगदः ज्योतिषाम्बो न संसृष्टम् विकुर्वद् ब्रह्म वीक्षितम् महीं गन्धगुणामाधात् कालमायांशयो गतः भूतानां नभ आदीनां यद्यद्भव्यावरावरम् भूतानां नवहातीनां यत्तद् भव्यावरावरं वरावरं भूतानां नवहातीनां यत् भव्यावरावरं तेषां परानुसंसर्गात् यथा संख्यं गुणान् विदुः तेषां परानुसंसर्गादे यथा संख्यं गुणान् विदुः तेषां परानुसंसर्गादे यथा संख्यं गुणान् विदुः भूतानां नवहातीनां यत् भव्यावरावरं तेषां परानुसंसर्गादे यथा संख्यं गुणान् विदुः एते देवा कला विष्णोः कालमायांशलिङ्गिनः नानात्वात् स्वक्रियानीशाः रोचुः प्राञ्जलयो विभुम् देवाऊचुः देवावूचुः नमाम ते देवपदारविन्दम् नमाम ते देवपदारविन्दौ प्रपन्नतापोपशमातपत्रम् प्रपन्नतापोपशमादपत्रौ यन्मूलकेता यतयोञ्जसोरु यन्मूलकेतायतयोञ्जसोरु संसार दुःखं बहिरुक्षिपन्ति संसार दुःखं बहिरुक्षिपन्ति देवावूचुः नमाम ते देवपदारविन्दौ प्रपन्नतापोपशमादपत्रौ यन्मूलकेदायदयोञ्जसोरु संसार दुःखं बहिरुक्षिपन्ति दातर्यदस्मिन् भव ईश जीवाः तापत्रयेनोपगता न शर्म आत्मल्लभन्ते भगवन्तवाङ्घ्रिच्छायां स विद्यामत आश्रयेम मार्गन्ति यत्ते मुखपद्मनीडैः
मार्गन्धियते सुखपद्मनीडैः मार्गन्धियते सुखपद्मनीडैः मुखपद्मनीडैः सुखपद्मनीडैः मुख मुखपद्मनीडैः मार्गन्धियते मुखपद्मनीडैः मार्गन्धियते मुखपद्मनीडैः छन्दःसुपर्णैर्षयो विविक्ते छन्दःसुपर्णैर्षयो विविक्ते छन्दःसुपर्णैर्षयो विविक्ते यस्यागमर्षोदसरिद्वरायाः यस्यादहर्षोदसरित्वराय यस्यादमर्षोदसरित्वरायाः पदं पदं तीर्थपदः प्रपन्नाः पदं पदं तीर्थपदप्रपन्नाः पदं पदं तीर्थपदप्रपन्नाः मार्गन्धियते सुखपत् मुखपद्मनीडैः छन्दःसुपर्णैर्षयो विविक्ते यस्यादमर्षोदसरित्वरायाः पदं पदं तीर्थपदं प्रपन्नाः यच्छ्रद्धया श्रुतवत्या च भक्त्या संमृज्यमाने हृदये वधाय ज्ञानेन वैराग्यबलेन धीरा व्रजेम तत्तेऽङ्घ्रि सरोजपीठम् विश्वस्य जन्मस्थिति संयमार्थे विश्वस्य जन्मस्थिति संयमार्थे विश्वस्य जन्मस्थिति संयमार्थे कृतावतारस्य पदाम्बुजं ते कृतावतारस्य पदाम्बुजं ते कृतावतारस्य पदाम्बुजं ते व्रजेम सर्वे शरणं यदीश व्रजेम सर्वे शरणं यदीश व्रजेन सर्वे शरणं यदीश कृतं प्रयच्छत्यभयं स्वपुंसाम् सुदं प्रयच्छत्यभयं स्वपुंसाम् स्मृतं प्रयच्छत्यभयं स्वपुंसाम् विश्वस्य जन्मस्थिति संयमार्थे कृतावतारस्य पदाम्बुजं ते व्रजेम सर्वे शरणं यदीश मृदं प्रयच्छत्यभयं स्वपुंसाम् यत्सानुबन्धे सति देहगेः ममाहमित्यूढदुराग्रहाणाम् पुंसां सुदूरं वसतोऽपि पुर्याम् भजेम तत्ते भगवन् पदाब्जम् तान् वैह्य सद्वृत्तिभिरक्षिभिर्ये तान्वैक्य सत्वृत्तिभिरक्षिभिर्ते तान्वैक्य सत्वृत्तिभिरक्षिभिरक्षिभिर्ते अक्षिभिर्ये अक्षिभिर्ये पराहृतान्तर्मनः परेश पराहृतान्तर्मनसः परेश पराहृतान्तर्मनसः परेश पराहृतान्तः मनसः परेश पराहृतान्तर्मनः विसर्गम्
पराहृतान्तः मनसः परेश पराहृदान्तः मनसः परेश पराहृदान्तः मनसः परेश अतो न पश्यन्त्युरुगाय नूनम् अतो य पश्यन् युरुगाय नूनम् अतो य पश्यन् युरुगाय अथो नूनम् न पश्यन् उरुगाय नूनम् अतो न पश्यन्त्युरुगाय नूनम् अतो न पश्यन्त्युरुगाय नूनम् एते पदन्यासविलासलक्ष्म्याः एते पदन्यासविलासलक्ष्म्याः एते पदन्यासविलासलक्ष्म्याः तान्वैक्यसत्कृतिभिः रक्षिभिर्ते बिर्ये परारुदान्तः मनसः परेश अतो न पश्यन्त्युरुगाय नूनम् एते पदन्त्यासलिलासलक्ष्म्याः पानेन ते देवकथा सुधायाः प्रवृद्धभक्त्या विशदाशया ये वैराग्यसारं प्रतिलभ्य बोधम् यताञ्जसान्वीयुरकुण्ठदिष्ट्यम् तथा परे चात्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठाम् तथा परे चात्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठाम् तथा परे चात्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठाम् त्वामेव धीराः पुरुषं विशन्ति त्वामेव धीराः पुरुषं विशन्ति त्वामेव धीराः पुरुषं विशन्ति तेषां स्वमस्यान्न तु सेवयाते तेषां श्रमस्यान्न तु सेवयाते तेषां श्रमस्यान्न तु सेवयाते तथा परे चात्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठाम् त्वामेव धीराः पुरुषं विशन्ति तेषां श्रमस्यान्न तु सेवयाते तत्ते वयं लोकस्य शिक्षयाद्य त्वयानुसृष्टाः त्रिभिरात्मभिस्म सर्वे वियुक्ताः स्वविहारतन्त्रम् न शक्नुमः तत्प्रतिहर्तवेते यावद्बलिं तेजः रामकाले यावत् बलिं तेजः रामकाले यावत् बलिं तेजः रामकाले यथा वयं चानमदाम यत्र यथा वयं च नमदाम यत्र यथा वयं च नमदाम यत्र यतो भयेषां त इमे हि लोकाम् यतो भयेषां त इमे हि लोका यतो भयेषां त इमे हि लोका बलिं हरन्तोन्नमदन्त्यनूहाः बलिमरन्त्यो न वदन्त्यनूहाः बलिमरण्यो न वदन्त्यनूहाः यदा बलिं तेजः रामकाले
यथा वयं चान्नमदाम यावत् बलिं तेज यथा यावत् बलिं तेजः रामकाले या ಅದು சொல்லிட்டேன் यावत् बलिं तेज रामकाले यथा वयं चान्नमदाम मदाम यत्र यदोपयेषां त इमे हि लोका बलिमरण्योन्न मदन्त्यनूहाः त्वं नः सुराणाम् अपि त्वं नः सुराणाम् असि सान्वयानाम् कूटस्थ आद्यः पुरुषः पुराणः त्वं देव शक्त्यां गुणकर्णयोनौ रेतस्त्वजायां कविमादधेजः ततो वयं सत्प्रमुखाय दत्ते ततो वयं सत्प्रमुखाय दत्ते ततो वयं सत्प्रमुखाय दत्ते बभूविमात्मन् करवाम किं ते बभूविमात्मन् करवाम किं ते बभूविमात्मन् करवाम किं ते त्वं न स्वचक्षुः परिदेहि शक्त्या त्वं न स्वचक्षुः परिदेहि शक्त्या त्वं न स्वचक्षुः परिदेहि शक्त्या देवक्रियार्थे यदनुग्रहाणाम् देहक्रियार्थे यदनुग्रहाणां देवक्रियार्थे यदनुग्रहाणां ततो वयं तत्प्रमुखाय दत्ते बभूविमात्मन् करवाय किं ते त्वं न स्वचक्षुः परिदेहि शक्त्या देवक्रियार्थे यदनुग्रहाणाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे पंचमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द प्रेमिकेत्म सद्गुरु महाराज की जय राधे कृष्णा राधे कृष्ण।